श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। वेदांत देशिकः विरचितं भूस्तुतिः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। सङ्कल्पकल्पलतिकाम् अवधिं शमायाः स्वेच्छावराह महिषीं सुलभानुकम्पां विश्वस्य मातरमकिञ्चन कामधेनुं विश्वम्भरामशरणः शरणं प्रपद्ये। सङ्कल्पकल्पलतिकाम् अवधिं शमायाः स्वेच्छावराह महिषीं सुलभानुकम्पां विश्वस्य मातरमकिञ्चन कामधेनुं विश्वम्भरामशरणः शरणं प्रपद्ये। त्वां व्याहृति प्रथमतः प्रणव प्रियं ते संवेदयत्यखिल मन्त्रगणस्त्वमेव इत्थं प्रतीत विभवामितरेष्विधानीं स्तोतुं यतावदवनेक इवार्हति त्वां नित्यं हिताहित विपर्यय बद्ध भावे त्वद्वीक्षणैक विनिवर्त्य बहुव्यपाये मुग्धाशरैरखिल दारिणि मोदमाना मातस्तनन्दय धियं मयि वर्तयेताः संकल्प किंकर चराचर चक्रवालं सर्वातिशायिनीमनन्त शयस्य पुंसः भूमानमात्म विभवै पुनरुक्तयन्ति वाचाम भूमिरपि भूमिरसि त्वमेका वेदस्तृणावधि विहार परिच्छदं ते विश्वं चराचरतया व्यतिभिद्यमानम् अम्ब त्वदाश्रिततया परिपोषयन्ति विश्वम्भरस्य दयितासि तदेकनामा सर्वं सहेत्य वनिरित्य जलेति मातः विश्वम्भरेति विपुलेति वसुन्धरेति अन्यानि चान्य विमुखान्यभिमान् अभिधान वृत्त्या नामान्यमूनि कथयन्ति तवानुभावम् तापान् क्षिपन् प्रसविता सुमनोगणानां प्रच्चाय शीतलतल प्रदिशन् फलानि त्वत्सङ्गमाद् भवति माधविलब्धपोषः शाकाशतैरधिगतो हरिचन्दनोऽसौ स्मेरेण वर्तितरसस्य मुखेन्दुनाथे निस्पन्दतां विजहतो निजया प्रकृत्या विश्रान्ति भूमिरसितत्वतरङ्ग पंक्तेः वेलेव विष्णु जलतेरपृथक् भवन्ति स्वाभाविकेव सुमति श्रुतिभिर्विभाव्ये पत्युर्महिम्नि भवतीं प्रतिपन्नवासां शङ्के विमानवहन प्रतिमासमानाः स्तम्भेरमप्रभृतयोऽपि वहन्ति सत्त्वाः सम्भावयन् मधुरिपु प्रणयानुरोधात् वक्षस्थलेन वरुणालय राजकन्या विश्वम्भरे बहुमुख प्रतिपन्न भोगः शेषात्मना तु भवतीं शिरसा ददाति क्रीडा वराह दयिते कृतिनश्चितीन्द्राः संक्रन्दनस्तदितरेऽपि दिशामधीशाः आमोदयन्ति भुवनान् यलिकाश्रितानाम् अम्ब त्वदङ्घ्रिरजसां परिणामभेदैः भूतेषु यत्त्वदभिमान विशेषपात्रं पोषं तदेव भजति इति विभावयन्तः भूतं प्रभूत गुणपञ्चकमाद्यमेतत् प्रायो निदर्शनतया प्रतिपादयन्ति कान्तस्तवैष करुणा जलधि प्रजानाम् आज्ञातिलङ्घनवशात् उपजात रोषः अह्नाय विश्वजननी शमया भवत्या सर्वावगाकन सहामुपयात्यवस्थाम् आश्वासनाय जगतां पुरुषे परस्मिन् आपन्न रक्षण दशाम् अभिनेतु कामे अन्तर्हितेतर गुणाद बलास्वभावात् औधन्वते पयसि मज्जनमभ्यनैषीः पूर्वं वराह वपुषा
पादाहता प्रलयवारिदयस्तवासन् उद्वाहमङ्गलविदे रुचिता मृदङ्गाः व्योमातिलङ्गिनि विभो प्रलयाम्बुराशौ वेशन्तलेश इव मातुमशक्यमूर्तेः सद्यः समुद्रवसने सरसैरकार्षीः आनन्दसागरमपारमपाङ्गपातैः दंष्ट्राविदारितमहासुरशोणिताङ्गैः अङ्गै प्रियस्तव दते परिरम्बलीलां सा ते पयोधि जलकेलि समुत्थितायाः सैरन्द्रिकेव विदते नवमङ्गरागम् अन्योन्यसंवलन चृम्बिततूर्यघोषैः संवर्त सिन्धुसलिलैर्विहिताभिषेका एकातपत्रयसि विश्वमितं गुणैस्वैः अध्यास्य भर्तुर अधिकोन्नतमं सपीठम् भर्तुस्तमालरुचिरे भुजमध्यभागे पर्यायमौतिकवती पृषतैपयोधेः तापानुबन्धशमनी जगतां त्रयाणां तारापते स्फुरसितारकिता निषेव आसक्तवासवशराशनपल्लवैस्त्वां संवृद्धयेषु बतडिद्गुणजालरम्यैः देवेश दिव्यमहिषीं धृतसिन्धुतोयैः जीमूतरत्नकलशैरभिषिञ्जतीद्यौः आविर्मदैरमरदन्ति विरुह्यमानां रत्नाकरेण रुचिरां रशनागुणेन मातस्त्रिलोकजननीं वनमालिनीं त्वां मायावराहमहिषीम् अवयन्ति सन्तः निष्कण्टकप्रशमयोगनिषेवनीयां छायाविशेषप्रभूत परिभूत समस्ततापां स्वर्गापवर्गसरणिं भवतीम् उशन्ति स्वच्छन्तसूकरवधूमवतूदपङ्कां गण्डोज्ज्वलां गहनकुन्दलदर्शनीयां शैलस्तनीं तरल निर्जरलम्बहारां श्यामं स्वतस्त्रियुगसूकरगेहिनि त्वं व्यक्तिं समुद्रवसनाम् उभयीं विभर्षीं निःसंशयैर्निगमसीमनि विष्णुपत्नी प्रख्यापितं भृगुमुखैर् मुनिभिप्रतीतैः पश्यन्त्यनन्तपरधीरर् संस्कृतेन पश्यन्त्यनन्तपरधीरसंस्कृतेन सन्तः समाधिनयनेन तवानुभावं संचोदिता करुणया चतुरः पुमर्तान् व्यातन्वती विविधमन्त्रगणोपगीता संचिन्त्य सेव सुमति स्थिरभक्तिबन्धैः अन्तर्बहिश्च बहुधा प्रणिधानदक्षैः क्रीडा गृहीत कमलादिविशेषचिह्नां विश्राणिता भयकरां वसुदेशभूतिं दौर्गत्य दुर्विषविनाश सुधानदीं त्वां संचिन्तयन् हि लभते धनधाधिकारम् उद्वेलकल्मषपरं परितादमर्षात् उत्संस्थितेन हरिमञ्जलिनाप्यदृश्यम् आकस्मिकोय मधिगम्य यति प्रजानाम् अम्ब त्वदीय करुणा परिणाम एव प्रत्येकमब्धनियुतैरपि दुर्व्यपोहात् प्राप्ते विपाकसमये जनितानुतापात् नित्यापराधनिवहात् चकितस्य जन्तोः गन्तुं मुकुन्द चरणौ शरणं शमे त्वं त्राणाभिसन्धिसुभगेऽपि सदा मुकुन्दे संसारतन्द्रवकनेन विलम्बमाने रक्षाविधौ तनुभृताम् अनघानुकम्पा मातः स्वयं वितनुषे महतीमपेक्षाम् धर्मद्रुहं सकलदुष्कृति सार्वभौमम् आत्मानभिन्यमनुतापलवोजितं मां वैतानसूकरपते शरणारविन्दे
सर्वं सखेन नु समर्पयितुं क्षमा त्वं तापत्रयीं निरवधिं भवती दयाद्राः संसारगर्मजनितां सपति क्षिपन्तः मातर्भजन्तु मधुरा मृतवर्षमैत्रीं मायावराहदयिते मयिते कटाक्षाः पत्युर्दक्षिणपाणिपङ्कजपुटे विन्यस्तपादाम्बुजा वामं पन्नगसार्वभौमसदृशं पर्यङ्कयन्ती भुजम् पोत्रस्पर्शलसत्कपोलपलका पुल्लारविन्देक्षणा सा मे पुष्यतु मङ्गलान्यनुदिनं सर्वाणि सर्वं सः पत्युर्दक्षिणपाणिपङ्कजपुटे विन्यस्तपादाम्बुजा वामं पन्नगसार्वभौमसदृशं पर्यङ्कयन्ती भुजम् पोत्रस्पर्शलसत्कपोलपलका पुल्लारविन्देक्षणा सा मे पुष्यतु मङ्गलान्यनुदिनं सर्वाणि सर्वं सः अस्येषाना जगत इति या श्रूयते विष्णुपत्नी तस्या स्तोत्रं विरचितमिदं वेङ्कटेशेन भक्त्या श्रद्धा भक्ति प्रचय गुरुणा चेतसा संस्तुवानः यद्यत् काम्यं सपति लभते तत्र तत्र प्रतिष्ठाम् अश्येषाना जगति इति या श्रूयते विष्णुपत्नी तस्या स्तोत्रं विरचितमिदं वेङ्कटेशेन भक्त्या श्रद्धा भक्ति प्रचय गुरुणा चेतसा संस्तुवानः यद्यत् काम्यं सपदि कलभते तत्र तत्र प्रतिष्ठाम् कवितार्किक सिंहाय कल्याण गुणशालिने श्रीमते वेंकटेशाय वेदांत गुरवे नमः इति भूस्तुतिः समाप्ताः।